नारायण धवलनलिनराजतचन्द्रमध्ये निषण्णङ्करधर्धवरपाशं स्थापयन् साङ्कुशं च अमृतवपुषमिन्दुक्षीरवर्णं त्रिनेत्रं प्रणमत सुरवन्द्यं मंशुसंवादयन्तं गलदमृतरसार्द्रं चन्द्रभग्न्यरगनेत्रं स्वगर्गलितमुद्रावेदपाशाक्षमालां स्फटिकरजतमुक्ता गौरमीशं नमामि। द्वारेशानवरन्ध्रगाहृदयगो वासुरगणेशो मनः शब्दाद्या गुरवः समीरदशकं त्वाधारशक्त्यात्मकं चिद्देवोऽथ महाविमर्शसहितं विमर्शशक्तिसहितः षाड्गुण्यमङ्गावलिः लोकेशः करणानि यस्य महिमा तं नेत्रनाथं स्तुमः। अत्र सौभाग्यार्थं महालक्ष्मी यागः चलति स्म। महालक्ष्मी यागे भगवतः मृत्युजित् इत्यस्य तत्र भावभेदेन यत् पुरा प्रोक्तं वीर दिव्य और शिशु भावेन पशु भावेन यत् प्रोक्तं तत्तत् भावभेदेन देवतायाः नेत्रनाथस्य भगवतः उत्संगे देव्याः ध्यानं भिन्नं वर्तते। पुरा चतुर्भुजा शंखचक्र गदा पद्मधारिण्याः ध्यानम् आसीत् पुष्टिकर्मणि। इदानीं घोरायाः अथवाष्टभुजा देवी चिन्तारत्नकरा शुभा कलशं धारये नित्यम् अमृतेन समन्वितं सोमसूर्यकरा देवी सितपद्मोपरि स्थिता निधीनां चोपरिष्टात् तु गजमङ्गलभूषिता ब्रह्मादिसुरसङ्घातैः पूजिता संस्तुता सदा ध्याता जप्त्वा महेशानी सिद्धिमुक्तिफलप्रदा। पुरा चतुर्भुजायाः ध्यानं मुक्त्वा इदानीम् अष्टाभुजायाः ध्यानम् अष्टासु भुजासु कलशं सोमसूर्यं सितपद्मोपरि स्थिताः चिन्तारत्नं हस्ते आदाय कलशं हस्ते आदाय और सितपद्मोपरि स्थिता निधीनां चोपरिष्टात् तु गजमङ्गलभूषिता। निधयः अष्टनिधयः भवन्ति पद्मनिधिः कच्छपनिधिः शङ्खनिधिः इत्यादीनां नवनिधीनां गजमङ्गलभूषिता ब्रह्मादि सुरसंघाते पूजिता संस्तुता सदा। एवं विधा ध्यात्वा जप्त्वा सिद्धि मुक्ति फलप्रदा। पुरा पुष्ट्यर्थं देव्याः आसीत् इदानीं सिद्ध्यर्थं मोक्षार्थं च देव्याः एवं विधं ध्यानं प्रोक्तम्। इष्टां तु देवदेवेशीं कुम्भस्थां पूजयेत् संप्रपूजयेत् पूर्वोक्तेन विधानेन यागे पूर्वोदिते शुभे पूर्वोक्त ध्यान योगेन कुंभमध्यगतां श्रियं जप्त्वा चाष्टोत्तरशतम् अभिषिञ्चेत् तु पूर्ववत्। कुंभस्थां देवीं पूजयेत् पूर्वोक्त विधानेन कुंभमध्यगतां श्रियं भगवतीं जप्त्वा। अत्र कुंभ इत्यस्य कुलकुंभ पुरा यत् सुवर्ण रजत और मृण्मयम् अपि कारयेत् ताम्र इत्यादि कुंभस्य लक्षणं प्रोक्तं। तेषु कुंभेषु
महालक्ष्मीं चिन्तयि तस्याचला महालक्ष्मी राज्यं वा यदभीप्सितं भौमान्तरिक्षसिद्धिं च दिव्यां चैवैश्वरीं शुभाम् ईहितं कामयेत् किंचित् सुप्रसन्ना प्रयच्छति। यह कुंभस्तां भगवतीं महालक्ष्मीं अर्चते सा प्रसन्ना एवं विधं फलं वितरति। आयुः आयुर्बलं यशः कीर्तिमेधा कान्ति श्रियो वपुः सर्वं विवर्धते तस्य यस्य वेश्मनि पूज्यते। यस्य गृहे भगवत्या एवं रूपं समर्च्यते तस्य आयुः विद्या इत्यादीनाम् अभिवृद्धिर्भवति। भवतां ग्रन्थः वर्तते अग्रे पठ्यताम्। यः कश्चित् अभिषिक्तो वा यश्च वा साधयेत् प्रिये पूर्वोक्तं सर्वमाप्नोति शान्तिं पुष्टिं करोति च। पठेतु लिखिता देवी यस्य वेश्मनि पूज्यते पूर्वोक्तेन विधानेन तस्य सर्वं प्रयच्छति। बहुनात्र किमुक्तेन सिंहस्येव यथा मृगः लायन्ते दिशा सर्वा दुष्टदोषाः सहस्रशः। मन्त्रबिन्दैश्च देवताराधनेन च सा देवते सा जप्ता सुपूजिता संग्रामकाले व्यातप्या खड्गपत्रलता स्थितः जयं प्रयच्छते तस्य रिपुर्दर्पापः भवेत्। संग्रामाग्रे सदा याच्या परराष्ट्रजिज्ञुषिमः अवश्यं जयमाप्नोति देवतेभ्यः प्रसादतः। अपि व्याधेशतार्तो वा दुःखदोषैः प्रपीडितः सर्वपापविलिप्तो वा कृत्याखार्कोदपीडितः मन्त्रैर्यन्त्रैः तथा ध्यानैर्जपहोमैर्विषादिकैः चूर्णलेपाञ्जनादीनि सुभगानि जयानि च निश्चिन्त्यरयो यत्र स्त्रियो वा पुरुषस्य वा पूजिता तेन विधिना तेषां सत्यन्दिरा भवेत्। आश्रित्य परमां देवीं भक्त्या सम्पूजयेत् यः यथा न दृश्यते दृष्टिः पापाचाररते नरैः मंत्रसिद्धैः तथा सुगुप्तैः समग्रैः कंचकैः तथा सुगुप्ता यस्तप्या भूतिता सिद्धिदा भवेत्। यस्य पूर्वं स्पष्टं जातं किम्? अपिव्याधिशतार्तो वा दुःखदोषैः प्रपीडितः सर्वा पापविलिप्तो वा कृत्या खार्खोदपीडितः मंत्रैः यन्त्रैः तथा ध्यानैः जपैर्होमैः विषादिकैः व्याधिशतार्तः शतव्याधि अनेक व्याधिभिः पीडिता अपि किं न स्यात्। बहुविधैः दुःखैः दोषैः कफवातात् पित्तादिभिः प्रपीडिताः अपि किं न स्यात्। सर्वेभ्यः पापेभ्यः महापातक पातक संकीर्ण और जाति भ्रंशकरेभ्यः पापीभ्यः विलिप्तः अपि किं न स्यात्। कृत्यादिभिः बाधितः किं अपि स्यात्। खार्खोदादि कृत्याभिः बाधितः अपि किं न स्यात्। मन्त्रैर्यन्त्रैस्तथा ध्यानैर्जपहोमैर्विषादिकैः चूर्णलेपाञ्जनादीनि कुहकानि च यानि च करिष्यन्त्यरयो यत्र। अरयः दुष्टविद्वेषिणः यदि तस्य साध्यस्य उपरि मन्त्रप्रयोगः यन्त्रप्रयोगः यन्त्रबलगहन इत्यादि बलगादियन्त्रप्रयोगः ध्यानानि सन्ति तस्य शत्रोः निग्रहार्थं यद् ध्यानादिकम् अनिष्टचिन्तनं क्रियते जप होमैर्विषादिके पुरश्चरणादिभिः चूर्णलेपाञ्जनादीनि चूर्ण वशीकरण उच्चाटनार्थं ये चूर्णं निर्मीयते रिपोः शत्रोः पादपांशुम् आदाय धूलिम् आदाय तेन पुत्तलिकां निर्माय तेन तस्यां पुत्तलिकायां
अभिचारः क्रियते अंजनादीनि अंजनेन स अप्रियदर्शनः भवति कुहकानि यत्किमपि चलचित्रं छायापुरुष छायाविभ्रंशकं विभ्रंशकः इत्यादि यत्किमपि अनर्थम् अनिष्टं भवति अरयः स्त्रियो वा पुरुषस्य वा पूजिता तेन विधिना तेन प्रत्यङ्गिरा भवेत्। तत् सर्वं प्रत्यङ्गिरा अस्य कृते पृथक् न उपासनीयम्। पुरा या विधि प्रोक्तं मृत्युजित् मंत्रस्य तया एव रीत्या आराधिताः सा किं भवति आराधनेन तया एव रीत्या आराधनेन स तु मृत्युजित् सिद्ध स एव किं भवति प्रत्यङ्गिरा भवति। प्रत्यङ्गिरायाः अत्र व्युत्पत्तिः विशिष्टा वर्तते, तत् मनसि स्थापनीयम्। प्रत्यङ्गिरा नाम प्रति अभिचारादि कर्तॄन् प्रति प्रत्यङ्गिरा नाम पुरापि एकवारं प्रत्यङ्गिरा भवेत्। प्रत्यङ्गिरा इत्यस्य प्रत्यङ्गिरा भवेत् दुष्प्रयुक्तास्त्रवत् रिपूणामेव स्वपक्षनाशिनी स्यात्। प्रत्यङ्गिरा भवति येन यद् अभिचारादिकं कृतं तत् अस्य कृते अथर्वणमन्त्रः अपि वर्तते। यां कल्पयन्ति नूरयः कृत्यां क्रूरां वधूमिव तां ब्रह्मणापनिर्णुतमः प्रत्यक्कर्तारमृच्छतु। तत् सर्वं प्रत्यङ्गिरा भवति। यदा ललितासहस्रनामादौ प्रोक्तं निवर्ति तत्क्रियां तं वैहन्ति प्रत्यङ्गिराः स्वयं, अर्थात् अविचारादि प्रशमनार्थं पृथक् काचित् प्रत्यङ्गिरादिदेवतायाः आराधना न करणीयम्। अनेनैव भगवत्या ललिताम्बिकायाः आराधनया वा मृत्युजित् भट्टारकस्य आराधनया वा सर्वम् अंजसैव सेत्स्यते। जनयन्ति च इति यावत् उक्तमर्थं निगमयति। भावभेदेन यष्टव्या साधकेन विपश्चिता एकवीरक्रमेणाश्च पूजिता वा सुरेश्वरी ददाति सर्वकामाश्च प्रसन्ना परमेश्वरी। अत्र सुरेश्वरी परमेश्वरी इति यतो हि महालक्ष्मी यागस्य विधानं वर्तते, इदानीं प्रकरणं महालक्ष्मी यागस्य वर्तते। अत्र मृत्युजित् भट्टारकस्य उत्संगे चतुर्भुजा शंखचक्र गदा पद्महस्ता महालक्ष्मी ध्यायते। यद्वा अष्टभुजा महालक्ष्मी ध्यायते तस्याः आराधनया एकवीराक्रमेण एकवीर नाम कश्चित् क्रमः तन्त्रशास्त्रे एकवीरा शास्त्रं वर्तते, आगमः वर्तते। तस्मिन् यत् तन्त्रं वर्तते तया रीत्या पूजिता वा सुरेश्वरी ददाति सर्वकामाश्च प्रसन्ना परमेश्वरी। सर्वान् कामान् ददाति, मुक्तिं भुक्तिं च ददाति। कामान् अपि ददाति, भुक्तिं च ददाति, मुक्तिं च ददाति। भावभेदेन इति युक्तिं स्फुटयति। शैव वैष्णव सिद्धान्त भेदेनैव सुपूजिता भक्तानां चित्तभेदेन फलदा परमेश्वरी। एका एव या भगवती शैव सिद्धांत रीत्या वैष्णव रीत्या सिद्धांत रीत्या रौद्र इत्यादि रीत्या यदानीं पूजिता सा चित्तभेदेन तत्तत् प्रवृत्ति अनुसारेण कामना अनुसारेण फलं प्रयच्छति। चिन्तामणि यथा लोके चिन्तितार्थ फलप्रदः तथैषा तु महालक्ष्मी सर्वकाम फलप्रदा। देवासुर मनुष्याश्च नाग गंधर्व किन्नराः दैत्यास दानवा यक्षा राक्षसाश्च पिशाचका भूतवेताल योगिन्यो मातरो गुह्यकादयः डाप्यो डामरिका देव्यो भगिन्यो दूतयस्तदा तथा योगेश्वराः सर्वे यागसिद्धि समुत्कटाः महासिद्धि प्रसादेन सर्वे सिद्धाः सुसिद्धिताः। इदानीं देवाः प्रसिद्धाः, असुराः प्रसिद्धाः, मनुष्याश्च प्रसिद्धाः, नागापि प्रसिद्धाः।
गंधर्वापि प्रसिद्धा, किन्नरा प्रसिद्धा, दैत्याः दितेः अपत्याः दैत्याः, दानवाः दानवापि, यक्षाः यक्षाः पश्चात् भवन्ति राक्षसाः। राक्षसाः पिशाचकाः। यक्षाः सन्ति, इमेपि ब्रह्मणः सकाशात् उत्पन्ना, प्रजापतेः सकाशात्। तो एकः यक्षाश्च समुत्पन्ना, राक्षसाश्च समुत्पन्ना, ते उत्पन्ना एव अतीव बुभुक्षिताः बभूवतु बभूवुः, उत्पन्ना एव। तो एकः तेषु जक्षः जक्षत इति ब्रुवाणाः भोक्तुम् उद्यताः। ब्रह्माणमुद क्रोधरक्ते क्षणावत्तुं हन्तुं ब्रह्माणमुद्यता। क्रोधरक्ते क्षणाव अत्तुं ब्रह्माणमुद्यता, ब्रह्माणं स्वपितरं भोक्तुं ते उद्यताः। तो ये भोक्तुम् इच्छन् तं प्रति धावति स्म यः, तस्य नाम जक्षत। जक्षत नाम भक्षताम्, भक्षत भक्षति ब्रुवाणा, ते बभूवुः यक्षाः, जकार यकारयोः ऐक्यात्। मामा जक्षत रक्षत इति अन्यः पुत्रः कथयति स्म, अकथयत् यत् असौ अस्माकं पिता एनं न भक्षतां किन्तु रक्षताम्। यै रक्षत इति प्रोक्तं ते राक्षसाः भुवन् और अन्ये यक्षाः। इदानीं पिशाचा, यक्ष राक्षसाः प्रसिद्धाः, पिशाचा अशुचिस्थानादि निवासिनः उल्कामुखाः। पिशाचाः भवन्ति, पैशाच अशुचिस्थानादिवासिनः, ते अशुचि अत्र यत् अपवित्रस्थानेषु यत्र भवति किं विसर्गादिकं क्रियते, नैऋत्यस्थाने यत्र अमेध्यम् अपवित्रं स्थाप्यते, तत्र तेषां स्थितिर्भवति। ते उल्कामुखाः, तेषां मुखात् वह्निः निर्गच्छति। पिशाचाः अशुचिस्थानादिवासिनः नैऋत्तिकी व्युत्पत्ति पिशाचानां पिशितम् अश्नन्ति इति पिशाचाः। क्रव्याद भूतास्तु अतिबलाः, भूता पिशाचाः, भूताः अतिबलाः, क्षेत्रपालाद्यः, बेतालाः, शवशरीरावेशिनः श्मशानगाः। बेतालाः, वेतालाः भेत्तालाः, अलम भिनत्ति, ते शरीरां कुणपाम् आविश्य और तं चालयन्ति। तेन कश्चित् उपेक्षितः शव इत्यादीनि मार्गे निपतितं स्यात्, तम् आविश्य ते सतु चलति, जीवत्वत् चलति। शवशरीरावेशिनः श्मशानगाः वेतालाः। योगिन्यः योगाभ्यास आसादित प्रभावाः किन्तु न सिद्धा। योगेश्वराः योगिन्यः भवन्ति, योगाभ्यासेन यैः अणिमादि सिद्धयः सम्प्राप्ताः, परचित्ता अभिज्ञा इत्यादिकं यैः प्राप्तम्, और ये या च ता योगिन्यः किन्तु ब्राह्म्यादि परिवार भूताः न, किन्तु ते सम्यक् सिद्धा न भवन्ति। योगिन्यो योगाभ्यासा आसादित प्रभावा योगिन्यः। मातरो यत्तु अन्यत्र धातुनाथा अपि योगिनी इति पदेन निर्दिश्यन्ते। धातुनाथा नाम डरला कसाह, डाकिनी राकिनी लाकिनी हाकिनी याकिनी राकिनी काकिनी हाकिनी और साकिनी, ये षट चक्रेषु धातूनां ये त्वक असृक मांस मेधा अस्थि मज्जा
शुक्लधातूनाम् अधिनाथाः आसामपि योगिनी इति संज्ञा भवति योगिनी योगिन्यः तो इमा योगिन्यः निगृह्णन्ति और अनुगृह्णन्ति च योगाभ्यास आसादित प्रभावाः मातरो ब्राह्म्यादि परिवार भूता मातरो गुह्यकास्तथा ब्राह्म्यादि परिवार ब्राह्मी माहेश्वरी कौमारी वैष्णवी वाराही ऐन्द्री चामुंडा और अत्र चामुंडा और द्वितीय बहुरूपा महालक्ष्मी महालक्ष्मी बहुरूपा इति नामकृतम् ब्राह्म्यादि परिवार भूताः योगेश्वरा योगेन परतत्वैक्येन ये ईश्वराः न तो मितसिद्धिरसिकाः तो गुह्यकाः डाव्यः इति अत्र न स्पष्टम् डाव्या डावी तत्र हिन्द्यामपि न वर्तते हिन्द्यामपि डावी और डामरिका डामरिका इति डावी डामरिका डावी कश्चित् ये बाधा भवति पिशाच राक्षस इत्यादिवत् डावी डामरिका डामरिका डावी डाव्यो डामरिका देव्यो भगिन्यो दूतयस्तथा तो आसामपि परिवाराः सन्ति आसामैव भगिन्यः भगिन्यो दूतयस्तथा दूतयः पंच पद्मा शंख पद्मा शंख चित्रा पंचदूती दूती क्रमं भवति दूती क्रमं दूतयः दूती यागे यासां दूतीनां व्यापारः अस्माभिः अधीतं तन्त्रालोकस्य 29तमे आहनिके दूतयः तो अत्र यतोहि विघ्नादि उत्पादकत्वात् अत्र दुर्दूती दूती इति स्थाने दुर्दूतीनां ग्रहणं स्यात् दुर्दूतीनां तो वरं दूतीरहितं यागः दुर्दूती यागं तु न कुर्यात् इति तन्त्रालोके लिखितं तथा योगेश्वरा सर्वे यागसिद्धिसमुद्घटाः महासिद्धिप्रसादेन सर्वे सिद्धाः सुसिद्धिदाः आकराः सर्वसिद्धीनां महालक्ष्मीर्महाबलाः आश्रितानां च भक्तानां साधकानां वरप्रदा अस्या परा हि जगतो नान्या काचित् सुखप्रदा अणिमादिगुरा ये सर्वज्ञात्याश्च ये परे ते सर्वे अस्याः प्रसादेन सिद्ध्यन्ते नात्र संशयः भूत पेता वेताल योगिनी डाकिनी इत्यादि क्षुद्रा देवतान् आरभ्य और अन्ते क्वपर्यन्तं यागसिद्धि समुत्कटाः योगेश्वराः दूती भगिन्यः देव्याः डामरिका पर्यन्तानां सर्वेषां सिद्धिः सर्वासां सिद्धिः अनया अर्थात महालक्ष्म्याः प्रसादेन इमे सर्वे सिद्धाः तत्तत् सिद्धिं प्रयच्छन्ति अर्थात येषां कृते एकैकं कृत्वा श्मशानादौ गत्वा अनुष्ठानं न अपेक्षते केवलम् उक्तरीत्या कुंभ इत्यादौ महालक्ष्म्याः ध्यानं कृत्वा अर्चनं पूजनादिकं विधाय एता सर्वापि इमाः देवताः अंजसैव सिद्ध्यन्ते भगिनी इति ब्राह्म्यादीनाम् अंशेन समुत्पन्नः दूतयः अत्रापि ब्राह्म्यादीनां परिवार इत्येव लिखितं मातरः अत्र अस्माकं मते तु मातरः भवन्ति मातरो लोकमातरः गौरी पद्मा शची मेधा सावित्री विजया जया कानि सन्ति दिवाकर महाभाग जी स्वामी गौरी पद्मा शची मेधा आसामैव माता इति पदे निर्देशः भवति भगिन्यः अपि सर्वापि मातरः भगिन्यः योगिन्यः यागसिद्धिसमुत्कटाः सर्वे महासिद्धिप्रसादेन
अर्थात महालक्ष्म्याः प्रसादेन सर्वे सिद्धाः सुसिद्धिताः अर्थात सर्वे सिद्धाः सुसिद्धिताः आकारः सर्वसिद्धीनां महालक्ष्मीर्महाबला महाबला महालक्ष्मी सर्वासामेव सिद्धीनां आकारः निकेतनः आश्रितानां च भक्तानां साधकानां वरप्रदा। तो तत्र प्रकृतिरूपत्वात् केवलं सर्वेषु केवलं देवादिषु एव भगवती देवतादीनाम् एव तावत् आधारभूता नास्ति, किन्तु यक्ष पिशाच गन्धर्व असुराः सर्वेपि देवीम् उपासते, असुरादयः अपि सर्वेषाम् उपासना देव्याः महालक्ष्म्याः भगवत्याः उपासनया सर्वेपि मे प्रसन्नाः भूत्वा प्रसन्नाः सिद्धिं प्रयच्छन्ति। अस्या परा हि जगतो नान्या काचित् सुखप्रदा अणिमादिगुणा ये च सर्वज्ञात्याश्च ये परे ते सर्वे यस्याः प्रसादेन सिद्ध्यन्ते नात्र संशयः। तो एतावता सकाम फलाभिसन्धिरहितं यत् भगवत्याः महालक्ष्म्याः यागः क्रियते तस्य फलं प्रोक्तम्। मोक्षार्थिना पठ्यतां दिवाकर जी। मोक्षार्थिना प्रकटमुक्त्या स्थापयते पूर्वसंभारसहितं प्रासादे मनोरमे शक्तिशक्तिमतोर्योगं स्थापयित्वा ध्यानतः जनमान्तसहस्रेन्दूरकतापं समुपासितं तत्क्षणान्नश्यते राशिपानले स्थापितो वा विनिश्चितैः ज्ञानरुद्ररथे सर्वान् दशपूर्वान् दशावरान् दशपूर्वान् दशावरान् कुलान् उद्धरते एवं विधाः साधकः। मोक्षार्थिना प्रकर्तव्य एकवीरस्तु पूर्ववत्। एकवीर नाम एकवीर कस्मिंस्तंत्र विशेषे एकवीर क्रमः वर्तते। एकवीर क्रम रीत्या मोक्षार्थिना यः केवलं मोक्षम् इच्छति तेन अमृतेशैक विषय अर्थात एकवीर यः सर्वम् अमृतेश भगवतः अमृतेश्वरस्य एव प्रसादार्थं सर्वं करणीयं, तेन मोक्षः भवति। यह मोक्षमपि इच्छति और बुभुक्षोर्मोक्ष भोगमपि सिद्ध्यति इच्छति तेन शक्ति संयुक्तं प्रतिष्ठापयते विभुं, तेन शक्ति युक्तं विभुं भगवान नेत्रम शक्ति संयुक्तं स्वशक्ति संयुक्त। अत्र विभु इति पुरा यत् प्रोक्तं तत्र भगवतः विष्णोरेव तावत् अभिप्रायः। शक्ति संयुक्तं प्रतिष्ठापयते पूर्व संभार संयुक्तं प्रासादयितुं मनोहरं विशाल प्रासादं सर्वे संभारादिभिः संयुक्तं समृद्धं प्रासादे भगवतीं परमेश्वरं देवीं च प्रतिष्ठाप्य शक्तिमतोर्योगं स्थापयित्वा विधानतः तत्र उभयोः संयोगात् यामलक्रमेण उभयोः जन्मान्तरसहस्रेषु यत् पापं समुपार्जन तत्क्षणात् नश्यति देवी तूलराशिवान्तरे। एवं यः प्रासादे रम्ये स्थाने बहु विभवपूर्वकं वैभवपूर्वकं यदि भगवतीम् आराधते यद्वा विभुम् आराधते उभयोः संघट्टं यामलं वा आराधते तस्य संपूर्णं जन्मान्तरसहस्रेषु कृतं पापं नश्यति तत्क्षणात् नश्यति देवी। इष्टमात्रस्तु देवेश स्थापितो वापि दीक्षितैः। यदि इष्टस्य तस्मिन् इष्ट देवतायाः तस्मिन् प्रासादादौ स्थापना मात्रम् अपि क्रियते और दीक्षा मात्रेण अपि सः सर्वान् कुलान् दशपूर्वान् दशावरान् दशगात्रं भवति सपिण्डीकरणे पूर्वतरान् दशपूर्वान् दशापरान् दशापरान् और दश संततिः पुत्र प्रपौत्र इत्यादि सर्वेषाम् उद्धारं करोति, वंश्यान् उद्धरति।
यावत् प्रासादलिंगे च प्रतिमा चित्रभित्तिषु तत् प्रासादे भवने भवने यत् लिंगम निर्मितं प्रतिमा चित्रभित्तिषु चित्रभित्ति इत्यादि चित्रितं यत् प्रतिमासु चित्रे भित्तिः कुड्यादौ पाषाणे धातुषु धातुः ताम्र रजत रुक्म सुवर्णादि धातुषु ध्वजेषु ध्वजयष्टिषु संख्यानं परमाणूनां तावत् कालं भुनक्ति सः यावत् काल प्रासादे लिंगे प्रतिमा चित्र भित्ति पाषाण धातुषु ध्वजयष्टि ध्वजस्य यत् दण्डः भवति दण्डे यावत् संख्याकाः परमाणवः सन्ति तावत् कालं सः भोगम् अश्नाति। समुद्राः सरितो यावत् मरुच्चन्द्रार्कभूमयः कियदवधिकं यावत् चंद्र अर्घ भूमि यावत् कालं तिष्ठति तावत् स भोगान् सदाशिवे तत्त्वे प्रविश्य भोगान् भुक्त्वा निर्वाणम् अवाप्नुयात्। सदाशिवे तत्त्वे भोगान् भुक्त्वा तदनन्तरं सदाशिवे स्वकलान्ते लीयते सचराचरम् इहलोके सुखं भुक्त्वा अन्ते चापि परां गतिम्। तो येन बहुविभवः भोगपूर्वकं मोक्षः अपेक्षते अभीप्स्यते तेन भगवतश्च प्रासादादौ यन्त्रं प्रतिष्ठां कृत्वा तदनन्तरं तस्य समर्चनं विधेयम्। यथा समुद्रं सम्प्राप्य सिन्धुः समरसी भवेत् तथा शिवत्वमापन्नः पशुर्मुक्तो भवार्णवात्। सदाशिवे स्थित्वा स भोगान् भुङ्क्ते तदनन्तरं तम अतीत्य परशिवेन ऐक्यं प्राप्नोति। कथं प्राप्नोति? यथा समुद्रं सम्प्राप्य सिन्धुः समरसी भवेत्। प्रतिष्ठा फलमेतद्धि प्राप्नुयात् नात्र संशयः अदीक्षिते तु नृपतौ तत्सुतेषु द्विजातिषु। प्रतिष्ठाफलमेतद्धि प्राप्नुयात् नात्र संशयः। महालक्ष्म्याः यागं प्रतिष्ठां च उक्त्वा भूतोड्डामरदीक्षाम् आह। एतावता प्रासादभवनादौ भगवत्याः विग्रहस्य प्रतिष्ठायाः फलं प्रोक्तम्। ये बेर इत्यस्य कृष्णन् महाभागाः को अर्थः? बेरं कुर्यात्। ये बहुधा ये कश्चित् काञ्चीमठीयः ग्रन्थः वर्तते तत्रापि भगवत्याः पराम्बिकायाः मूर्ति इत्यादीनां प्रतिष्ठायाः स्थानं वर्तते, बहुविस्तरः अस्ति। तत्र बेरं कुर्यात् इति बेर इति पदस्य द्रविडभाषायां कश्चित् अर्थविशेषः भवति किम्? बेर वदनीपदं तु प्रसिद्धो अर्थः, तत्तु प्राकृते बेर इति कथ्यते। तत्र बेरं कुर्यात्। बेर इत्यनेन को अभिप्रायः? अन्वेषणं करोमि। एतावता यदि राजा यतो हि प्रासादादिवर्णनात् तत् एतावता यत्किमपि प्रोक्तं तत्सर्वं राजकल्पानां कृते राजप्रभृतीनां कृते वर्तते। यदि राजा अदीक्षितः तर्हि राजपुत्रेण करणीयं। नृपतौ तत्सुतेषु द्विजातिषु भोगालसेषु वा देवी कर्मदोषैश्च अदीक्षित इति अप्राप्त दीक्षे सर्वस्मिन् नृपसुतादौ तु दीक्षिते अपि सम्यक् प्रजापालन पातकस्य संभाव्यत्वात् द्विजातिषु प्राप्त दीक्षेषु अपि दृढजाति ग्रहान्निवृत्तेः भोगालसेषु इति सबीज दीक्षितेषु अपि जाति भोगासंगत्वात् लुप्त समयेषु समयपालन परोपि वा यो देव दोष विघ्नितत्वात् लुप्त समयः संभाव्यते
तेषु एव मृतेषु बन्धुमुख्यादि आयात शक्तिपातेषु उद्धरणाय दीक्षार्थं परमेश्वरो यष्टव्य इति भाविग्रन्थेन सम्बन्धः। अदीक्षिते तु यदि नृपतिः राजपुत्रः द्विजातीनां दीक्षा न भवति, यद्वा भोगप्रसक्त्या भोगेषु प्रसक्त्याः तेषां समयलोपः तन्त्रालोकमते समयलोपः नाम वृद्धवाक्यं, समयः नाम वृद्धवाक्यं। वृद्धवाक्यं भवति वृद्धेभ्यः शिष्टाचारक्रमात् आगतः ललितोपासितुः न ललितोपासकः इक्षुखण्डं भक्षेत, ये भवति समयलोपः। यदि इक्षुखण्डः भक्षयति चेत् तस्य समयलोपः, तस्य समयलोपेन विकुर्वन्ति मरीचयः इति शास्त्रान्तरे लिखितं। तो एवं समयलोपेन भोगालसेषु वा देवी कर्मदोषैश्च विघ्निते, कर्मदोषैः यद् न करणीयं तत् करणात् अकरणस्य करणात् यत् प्रत्यवायः भवति तेषु एव मृतेषु अकृत्वा, यथा क्षीरपूर्णकलशम् अभिवन्देत, क्षीरपूर्णकलशम् अवलोक्य नानाविध क्रीडाकुलकुमार्यः सुवासिनीवृन्दं सिद्धलिङ्गिनं कुलघटं मत्तेभान् चीनांशुकान् किम् अन्यत् किमस्ति कुलवृक्षान् प्रणमेत अभिवन्देत पितृवनम् एतान् दृष्ट्वा अभिवन्देत। वृद्धवाक्यात् यदागच्छति अस्य नाम समयः। समय यदि न कुरुते पितृवनं भवति श्मशानं। श्मशानात् यदि क्वचित् गच्छन् तत्रापि अभिवन्दनं करणीयं। बीजमन्त्रम् इष्टमन्त्रं स्थित्वा श्मशानसविवन्दनं, तस्य नाम समयः। तो लुप्तसमयः दैवदोषविघ्नितत्वात् केनचित् विघ्नवशात्, यथा भवतां न बीजापुरम् अश्नीयात्, गणेशोपासकः बीजापुर किं भवति गग्गल इति पर्वतीय भाषायां तं न सेवेत। तो गग्गल इत्यस्य भोजनेन यदि कदाचित् दैववशात् भवेत् अपि सत्येन वैगुण्येन दुःखं प्राप्य म्रियेत, तस्य प्रशमनार्थम् अपि किं कुर्यात्, कर्मदोषैश्च विघ्नितैः दीक्षार्थं परमेश्वर इष्टव्यः इति भाविग्रन्थेन सम्बन्धः। बन्धमुख्याद् आयातशक्तिपातेन तेषु समुद्धारणार्थं। लुप्तसमयः यदि एभ्यः अभिभूतः जीवति तर्हि तु स्वयमेव परमेश्वरम् अग्रे वक्ष्यमाणरीत्या परमेश्वरम् आराधय यजेत। यदि स म्रियेत तर्हि तस्य ज्ञातिबान्धवाः कुलीना वा एवं कुर्युः। न चेष्टं न तपस्तप्तं न ध्यातं न प्रतिष्ठितं परमेश विषयं न कृतं यागादितेष्वपि पातित्येन मृतानां तु येषां नरकसंस्थितिः निदानैर्बहुभिर्देवी बालस्त्रीवृद्धातुरैः मृतेषु धरणार्थाय दीक्षार्थं परमेश्वरः यष्टव्यः पूर्ववद्देवः विशेषात् तत्र चाकृतिः। यदि एवं विधः समयलोपेन दुःखम् अनुभूय तेषां समयलोपेन विकुर्वन्ति मरीचयः, यद्वा क्रतुवैगुण्यम् अकरणे क्रतुवैगुण्यं नाम व्याध्यादीनां व्याधयः आधयश्च जायन्ते। समयलोपेन व्रतलोपेन यद्भवति तस्य प्रशमनार्थं तस्य शान्तिः यदि न क्रियते तर्हि तत् बहु क्लेशाय भवति, नरकाय भवति। अचेष्टं न तपस्तप्तं न ध्यातं न प्रतिष्ठितं परमेश विषयं न कृतं यागादितेषु पातित्येन मृतानां तु ये पतिताः येषां पातित्यं प्रसक्तं येषां नरकसंस्थितिः, ये पातित्यं अधोधा येषां गतिर्भवति तानहं द्विषतः क्रूरान्
संसारेषु नराधमान् क्षिपामि यजिस्रमशुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्ना मूढ़ा जन्मनि जन्मनि माम अप्राप्यैव कौन्तेय ततो यान्ति अधमां गतिम्। एवं ये अधमां गतिं प्राप्ताः तेषां ज्ञातिबान्धवाः कुलीनाः भ्रातादयः ये गुरुभ्रातरः कुलीनाः तेषां किं कुर्युः यष्टव्यः मृतेषु उद्धरणार्थाय दीक्षार्थं परमेश्वरः यष्टव्यः। कथं पूर्ववत् यथा पूर्वं यत् परमेश्वरस्य यज्ञविधानं प्रोक्तम् अस्य प्राक्तनेषु तद्वदेव, किन्तु अत्र आकृति विशेषः स्यात्। विशेष तत्र चाकृतिः। विशेषात् तत्र चाकृतिः। केवलं विशेष आकृतिं निर्माय तत्र पूजनं करणीयं। पूजा इत्यादि विधानं तु यथावत् पूर्वमेव भवति। कर्तव्या रजसावश्यं सादृशी सदृशी द्वादशाङ्गुला कार्या वागो मया देवी। पठ्यताम्। कार्या वागो मया देवी कुशैर्वा स्नानशोधिता दीक्षैव तत्र संस्कारः व्याप्ता व्यवस्थमानयेत्। तत्र टीका पठ्यते। टीकायां रजसा शालिचूर्णेन राजतेत्यपपाठः सदृशीति मृतदेहेन न चात्राधिवासः कार्यः इत्याह। केवलं भगवदर्चा होमानन्तरं मूलाधारादुदेत्य प्रसृतसुवितानन्तनाट्याध्वदण्डं वीर्येणाक्रम्य नासा गगनपरिगतं विक्षिपन् व्याप्तुमीष्टे यावत् होमाभिरामः प्रचिततरशिखा जालकेनाध्वचक्रं संच्छाद्याभीष्टजीवान्नयनमिति महाजालनाम प्रयोगः। महाजालप्रयोगः अस्माभिः तन्त्रशास्त्रे पठितं। तन्त्रसारेऽपि पठितं। तन्त्रसारे महाजालप्रयोगः आसीत्। तत् पुनः कदाचित् पुनरवलोकनीयं। गुरुवादिष्टसम्प्रदाययुक्ता मायाबीजावमर्षतो मायाजालेन यद्वा मध्ये नादः षण्ढस्वराः अवर्गकचा अनन्यौ अणनौ टतौ ङञणन पाद्या अष्टानुयादयो मूर्धाः। तत्र देवान् षण्ठस्वर स्वर अवर्णः अवर्गः आ इ उ ए ऐ ओ औ। அப்புறம் வந்து கச்ச கச்ச அங்க ஞ அண ந ட த इति वर्तते। ङ य न न तथा पवर्ग। माया बीजं समुच्चार्य चैतन्यं लिंग संयुतं शुद्धं मम्बुकणाकारं यत्र स्रोतोऽन्तरे स्थितं गृहीत्वा तत्प्रयोगेन महाजालेन युक्तितः गृहीतं हृदयं स्थाप्य बीजाभिख्या समन्वितम् इति ये महाजालप्रयोगः प्रोक्तम्। अणोश्च योजयेत् तस्यां पूर्णाहुत्या सह क्षिपेत्। तस्य मूर्तिं निर्माय प्राणप्रतिष्ठादिकं कृत्वा पूजनादिकं कृत्वा और पूर्णा जीव दीक्षावद अध्वशुद्धिं सकलां कृत्वा प्रतिकृतिं शिखावत् परे शिवाग्नौ जुह्यात्। ये आध्यात्मिक पक्षे शिवाग्नि विमर्शाग्नौ जुह्यात् और लौकिके पक्षे अग्न्याधानं कृत्वा तस्मिन् निक्षिपेत्। योजन्यां शिवति। योजनिका दीक्षा अपि अस्माभिः अधीतम्। शिष्यस्य योजनिका दीक्षा शिष्य चैतन्यं हृदयात् द्वादशान्तं नीत्वा तत्र अव्यक्तेन ऐक्यं यत् नयति तस्य नाम योजनिका दीक्षा। ततः सायुज्यभाग भवेत्। श्राद्धे सम्पूजयेत् देवम् अन्त्येष्टाओ अथवा यजेत। श्राद्धे तदनन्तरं यत् मासिकं तान्त्रिकं श्राद्धम् अत्र अभिप्रेतम्। श्राद्धे प्रतिष्ठा अन्त्येष्टिः। श्राद्धम् श्राद्धं भवति यत् वैदिकानां
ये केचित् लुप्तसमया एव मार्गद्विषो नराः प्राप्य मार्गं तु मुञ्चन्ति ये केचित् अधमा नराः अत एषां महाभागे अन्त्येष्टिं कथयामि। तेषां द्विधा अन्त्येष्टिर्भवति, वैदिकरीत्यापि भवति, ये मन्त्रेषु दीक्षिताः किन्तु प्रमादवशात् आलस्यात् अन्येन केनचित् अन्यतमेन दोषेण वा ये मन्त्रं नाराधते, मन्त्रालोके यत् मन्त्रदीक्षायाः अनन्तरं विद्याव्रतम् आचरणीयं षण्मासपर्यन्तं मासत्रयपर्यन्तं यत् प्रोक्तमासीत् तद् यैः न क्रियते ते ते अस्माकं मते ते प्रेता भवन्ति, तेषां प्रेतसंज्ञा भवति, तेषां मते तेषाम् अधोगतिर्भवति। मुञ्चन्ति ते केचित् अधमानराः प्राप्यं मार्गं तु मुञ्चन्ति, प्राप्यं मार्गं प्राप्य मन्त्रदीक्षां मोक्षाय यत् दीक्षादि मार्गं प्राप्य अपि एतं मार्गं परित्यजन्ति ते अधमानराः, तेषामपि अन्त्ये अन्त्यायिष्टिः स्यादेव। तो स्वयं कर्तुं न शक्नुवन्ति किन्तु तेषाम् अन्ये कुलीनाः कुलीनैः तेषाम् अन्त्येष्टि इत्यादिकं करणीयं। प्रतिष्ठाप्यं तथा देवी दग्धपिण्डे श्मशानके पूर्वोक्तैर्द्रव्यसंहारैर्गुरुणा प्राग्विधानतः पूर्वोक्तं भीषणं शक्तिद्वयसमन्वितं चतस्रोऽष्टावथो देवी पूर्वध्यानावलोकिताः पूर्वोक्तं फलमाप्नोति इत्याज्ञा पारमेश्वरी। प्रतिष्ठाप्यं तथा देवी दग्धपिण्डे श्मशानके, दग्धपिण्डे पृष्ठदे यत्र तस्य प्रतिष्ठा श्मशाने करणीयं। मृतनिलय प्रतिष्ठया अनुग्रह कार्यः अस्य विस्तरः वर्तते। श्रीविद्यार्णवतन्त्रस्य परिशिष्टे अस्य बहु विस्तरः वर्तते। प्रतिष्ठाप्यं तथा देवी दग्धपिण्डे श्मशानके, श्मशानके यदानीं दग्धपिण्डे पिण्डं शरीरं यदानीं सम्पूर्णं दह्यते पूर्वोक्तैर्द्रव्यसंहारैर्गुरुणा प्राग्विधानतः तत् देव्याः भीषणं रूपं शक्तिद्वयसमन्वितं भीषणं रूपं तत्र प्रतिष्ठापनीयम्। पूर्वोक्तं यथासि अष्टबाहो पंचवक्त्रं रूपम् आसीत्, पुरा एकवारम् अस्य प्रसङ्गः आगतः। रक्तवर्णं पुष्टिकरं सौम्यम् आसीत्, रक्तवर्णं भीषणं रूपम् आसीत्, शक्तिद्वयसमन्वितं चतरस्रो अष्टावधौ देवी पूर्वध्यानावलोकितः। तत्र चतुरस्र अष्ट पूर्वध्यानावलोकिताः सिद्धाद्या चतस्रः काल्यादिदूतिभिः सा अष्टौ पूर्वोक्तेन दशमाधिकारोक्तेन ध्यानेन अवलोकिता। दशमेधिकारे यादृशं रूपं प्रोक्तं भैरवस्य वामभागे दक्षभागे चतुर्षु दिक्षु भैरवस्य तत्र आसीत् न वा? रागादिदिक्षु ये देवताः आसन् देव्यः तासां किं रूपं किं वर्णं तस्य विस्तरः दशमेऽध्याये आसीत्, दशमे अधिकारे। तादृशं ध्यात्वा पूर्वोक्तफलमाप्नोति इत्याज्ञा परमेश्वरी। स पूर्वोक्तं फलं नाम यथा यदि कुलभ्रष्टः यद्वा समयभ्रष्टः समयलोपः न स्यात् तदानीं यादृशी सिद्धिरभविष्यत् तादृशीं सिद्धिं प्राप्नोति इत्याज्ञा पारमेश्वरी। केन नामन रूपेण चिदात्मपरमेशितुः अनुग्रहाय जगतां स्फुरन्नेत्रमुपास्महे। केन नाम न रूपेण चिदात्मपरमेश्वर केन अनुग्रहाय जगतां स्फुरन्नेत्रमुपास्महे। अर्थात यत् नाम लोकानाम् अनुग्रहार्थं चित्स्वरूप परमेश्वरस्य नेत्रं सर्वरूपेण केन नाम न रूपेण अर्थात ये काक्वा अर्थात सर्वेभ्यः नाम सर्वनामना सर्वेभ्यः रूपेभ्यः ये यत् नेत्रं परमेशितुः जगताम् अनुग्रहः यत् नेत्रं स्फुरति तं चिन्नेत्रं तं नेत्रनाथम् उपास्महे आराधयामः। अष्टादशोऽधिकारः।
एकोनविंशोऽध्याये छायाछिद्राणि सर्वाणि दूरदृष्टिप्रसरादयः यस्मिन् स्फुरति नश्यन्ति नेत्रोद्योतं तमाश्रये। ये ग्रन्थः वर्तते भवतां लक्ष्मीतन्त्रम् अस्ति न वा? वर्तते वर्तते। अहमर्थस्य लक्ष्मीतन्त्रस्य अहमर्थः हकारादि हकार लक्ष्मीतन्त्रस्य अहमर्थस्य अद्य मीमांसा भवति। तत्र पौर्वापर्यं ग्रन्थः नैव शक्यते, तस्य अधिगतिः। अधीत्य चित्तचित् अध्यायः च ग्रन्थः न प्राप्यते। न मम पार्श्वे वर्तते, किन्तु अध्यायः द्वितीयाध्यायत्ल ज्ञान षाड्गुण्य स्वरूपं पर्यन्तं भरणम् ऐश्वर्यं प्रद्युम्नार्थं पंचविंशति द्वितीयाध्यायस्य 15 श्लोकः। 15 नारायणाख्यातमतो ब्रह्म सनातनम् अहन्तया समाक्रांतो हि अहमर्थः प्रसिद्ध्यति। परब्रह्म यद् पुरा प्रोक्तं भगवान् नारायणो देवो भावो लक्ष्मीरहं परा। अहं भावः लक्ष्मी यथा ध्रुवमास् आत्मास्ति राधिका श्रीमद्भागवते वर्तते। ध्रुवमात्मास्ति राधिका, आत्मा राधिका वर्तते। अत्र अहमर्थः लक्ष्मी भावो लक्ष्मी अहं परा। परा लक्ष्मी अर्थात परा वाग्रूपिणी लक्ष्मी भगवतः नारायणस्य अहं भूता। तो अहम इति आदिमान्ते प्रत्यारित मातृकाक्षर रूपिणी अहम इति यः अपि सुसंगतम्। लक्ष्मी नारायणाख्यातम् अतो ब्रह्म सनातनम् अहमर्थसमुत्था च साहन्ता परिकीर्तिता अन्योन्येन अविनाभावात् अन्योन्येन समन्वयात्। किं नाम अहमर्थे अहमर्थसमुत्था च या अहमर्थः अहन्तया समाक्रांतो अहमर्थः प्रसिद्ध्यति। अहन्तया समाक्रान्तः यदानीं लक्ष्मीनारायणाख्यः ब्रह्म सनातन ब्रह्म अहन्तया समाक्रान्तः तदानीम् अहन्तया समाक्रान्तौ अहमर्थः प्रसिद्ध्यति। अहमर्थसमुत्था च साहन्ता परिकीर्तिता। यदानीम् अहन्तया समाक्रान्ता तदानीम् अहमर्थः प्रसिद्ध्यति। अहमर्थे या समुत्तिष्ठति सा अहंता इति नामधेय। अन्योन्येन अविनाभावात् अन्योन्येन समन्वयात् तादात्म्यं विद्धि संबंधं मम नाथस्य चोभयो। मम नाथस्य मम नाम लक्ष्मीनारायणस्य भगवतः नाथस्य अर्थात महालक्ष्म्याः अन्योन्यभावः अहमर्थेन अहंता की उच्यते और अहंतया समाक्रांतः अहमर्थः प्रसिद्ध्यते। एवं उभयो अहमर्थस्य अहंतयाः अन्योन्य अविनाभावात् अन्योन्येन समन्वयात्। अविनाभावः यस्य सति
अन्यस्य सिद्धि यस्य असति अन्यस्य सिद्धिर्न भवति, सद्भावः न भवति, अन्योन्य अविनाभावः। अन्योन्येन समन्वयात् यश्च अन्यः अन्यस्मिन् समन्वितम्। तो उभयथा तादात्म्यं भवति। तादृशेन तादात्म्येन मम नाथस्य मम नाम नारदः ब्रूते। नारदः एवं ज्ञापयति न वा ऋषीणां? मम नाथः भगवान् लक्ष्मी नारायणस्य उभयोः तादात्म्यम् अन्योन्य अविनाभावात् अन्योन्य समन्वयात् उभयोः सम्बन्धं वर्तते। ईदृशः सम्बन्धः अहमर्थं विना हन्ता निराधारा न सिद्ध्यति। यदि अहमर्थः नास्ति तर्हि अहन्ता न सिद्ध्यति। भवद्भावात्मकं रूपं समस्तव्यस्तगोचरम्। स्पष्टम्? परोक्षम च जगति प्रविचिन्त्यते। निरुन्मेषे अहंता परमेश्वरी। पुनः पुरा एकवारम् अहंता परिभाषिता, पुनः उच्यते उन्मेषरहिताः निरुन्मेषे निरुन्मेष। परोक्षम अपरोक्षम तदतीतम इंद्रियाद्यतीतम साक्षात् वा जगति प्रविचिन्त्यते। किम अहंता? निरुन्मेषे निरुन्मेषा सा हंता परमेश्वरी पारमेश्वरी वा। क्रोडीकृत्याखिलं सर्वं ब्रह्मणि व्यपतिष्ठते। उन्मेषस्तस्यो नाम यथा चंद्रोदये अम्बुधेः। निरुन्मेषे या अहंता भवति परोक्षे जगति निरुन्मेषे सा अहंता निरुन्मेषा इति नाम धेया। संपूर्णं जगतं क्रोडीकृत्य जगतीं व्याप्य स्वस्मिन् संस्थाप्य क्रोडीकृत्य सर्वं ब्रह्मणि व्यवस्थिते। ये अहमृते अमृतं ब्रह्मणि अनुवाक वर्तते। तस्मिन् सर्वं ब्रह्मणि व्यवतिष्ठते। तदानीम् उन्मेषः तस्य नाम जगत् तस्य ब्रह्मणः तदानीम् उन्मेष इति नाम। तस्य अवस्थायाः ब्रह्मणि सर्वात्मकत्वेन व्यवस्थितेः अविधानम् उन्मेषः। चंद्रोदये बुधे यथा समुद्रे समुद्रात् चंद्रमा उदयति तद्वत् तस्य उन्मेषः। अहं नारायणी शक्तिः लक्षणा तदा निमेषस्तस्य यो नाम संहृतौ परमात्मनः। तदानीं या शिक्षा लक्षणा या नारायणी शक्तिः भवति तस्य नाम निमेषः, तस्य नाम उन्मेषः। ये पूर्व श्लोकेन संबंधः। तस्य नाम उन्मेषः। और यदानीं संहृतौ इदानीं संहारः भवति तदानीं तस्य नाम भवति निमेषः। निमेषः। अहं नारायणी शक्तिः सुषुप्सा लक्षणा हि सा। सुषुप्सा लक्षणा सुषुप्सा सूयते सनंत वर्तते। सुषुप्सा सुषुपुषा शेतुं विच्छा सुषुप्सा। अहं नारायणी शक्तिः सुषुप्सा लक्षणा हि सा शिक्षाया ममोद्यन्त्या देवा लक्ष्मीपतेः स्वयं। अस्य हिंद्यां किं लिख्यतम्? मैं नारायण की ही शक्ति हूँ जो उनकी सुषुप्तावस्था में रहती हूँ और मुझे योग माया के नाम से जाना जाता है। देव लक्ष्मीपति स्वयं मुझे सृष्टि के लिए उत्प्रेरित करते हैं। ममोद्यन्ता देवी लक्ष्मीपतेः शिक्षायाः मां लक्ष्मीपतिः स्वयं माम् उद्यन्त्याः शिक्षायाः कृते मां प्रेरयति। अव्याहतमसंकोचमैश्वर्यं प्रविजृम्भते ज्ञानं तत्परमं ब्रह्म सर्वदर्शिनिरामयम्। तदनन्तरम् अव्याहतम् अव्यवहितम् असंकोचम देशकालवस्तु इत्यादि परिच्छेदरहितं यत् ऐश्वर्यं प्रविजृम्भते तदानीं सुशिक्षा काले सुशिक्षा समये तत् परमं ब्रह्मज्ञानं सर्वदर्शी सर्वं येन दृश्यते यत् यस्य ज्ञानेन सर्वं ज्ञातं भवति इत्यादि छान्दोग्ये यत् प्रोक्तं तादृशं ज्ञानं निरामयं तत्र सुख दुःखादिरहितं तत् ज्ञानं भवति। ज्ञानात्मिका तथा अहंता सर्वज्ञा सर्वदर्शिनी सा अहंता
ज्ञानात्मिका अर्थात आत्मनः ज्ञप्ति मात्रेण अवस्थानम अवस्थानात्मिका अहंता भवति सर्वज्ञ सर्वदर्शिनी ज्ञानात्मकं परम रूपं ब्रह्मणो मम चोभयो ममापि ज्ञानात्मकं रूपं संवित् स्वरूपं ब्रह्मणः अपि ज्ञानात्मकं ज्ञप्तिमात्रात्मकत्वं शेषम ऐश्वर्यवीर्यादि ज्ञानधर्म सनातनः अहमित्य आन्तरं रूपं ज्ञानरूपम् उदीर्यते। शेषम ऐश्वर्यम् अन्यत् यत् बहिर्मुखतया यत् भवति तत् किमस्ति? ऐश्वर्यं वीर्यं ज्ञानं धर्मः इत्यादि आन्तरं रूपं ज्ञानम् और किंचित बहिर्मुखतया मेषानन्तरं यत् रूपं भवति तत् ऐश्वर्यवीर्यादि सहितं प्रकाशकादिकं रूपं स्फटिकादिसलक्षणम् अतस्तु ज्ञानरूपत्वं मम नारायणस्य च। ये प्रकाशकादिक येषु स्फूर्तिः और किं भवति सत्ता चित छाया समावेशात् ब्रह्मैव ईश्वरतां व्रजेत्। ये ज्ञानरूपः ज्ञप्तिमात्रः भगवान् नारायणः सृष्टिक्षोन्मेषेण स्वशक्त्या पुरा ज्ञानात्मिका अहंता सर्वज्ञा सर्वदर्शिनी इत्यादि रूपेण या शक्तिः परिभाषिता या शक्तिः प्रोक्ता तया शक्त्या सह संपृक्तः। कथं संपृक्तः? स्फटिकादिलक्षणः संसर्गाध्यासेन अत्र संसर्गाध्यासः पद इति न प्रोक्तं क्वापि किन्तु ज्ञानरूपत्वं मम नारायणस्य च ज्ञानरूपत्वं और अन्येषां यदि प्रकाश्यं यत्किमपि जातं तस्यापि प्रकाशस्वरूपत्वं संसर्गाध्यासेन भवति। भगवतः वास्तविकं रूपं तु ज्ञानरूपत्वम् अव्याहतिर्यद्यत्या तदैश्वर्यं परं मम इच्छेति सोच्यते तत्तत् सर्वशास्त्रेषु पंडितैः इदानीम् ऐश्वर्यम् इत्यादीनाम् एकैकं कृत्वा तत्र परिभाषा क्रियते। उद्यत्याः सशिक्षोन्मेषेण यत् व्यवहितं न भवति यस्य व्याघातः न भवति तत् मम ऐश्वर्यम्। उद्यत्या ज्ञान एव ऐश्वर्यम् यस्य व्याहतिर्न भवति और यत् शिशिक्षायाः पूर्वं यस्य अतिरेकः न भवति शिशिक्षया न्यूनं न भवति और शिशिक्षायाः उद्यत्याः पूर्वभूमिकायाम् अपि यस्य अतिरेकं न भवति यत् अर्थात् यथावत् भवति तद् मम परमम् ऐश्वर्यम्। इच्छेति सोच्यते तस्य ऐश्वर्यस्य एव अपरपर्यायः इच्छा। तदेव परमेश्वरः इति। परमेश्वरः अत्र इच्छारूप एव अत्र प्रतिपादितं। स उच्यते तत्तत् तत्त्वशास्त्रेषु पंडितः तत्त्वशास्त्रेषु सा भगवतः ऐश्वर्यं परमम् ऐश्वर्यम् इच्छा इति पारमेश्वरी इच्छा एव भगवतः ऐश्वर्यम् इति उक्तम्। जगत प्रकृति भावों में यस शक्ति रीतिर्यते सृजन्त्या यच्छ्रमा भावो मम तद्बलम् इष्यते। ऐश्वर्यं बलम् इत्यादि षाड्गुण्यम् एकैकं कृत्वा इदानीं परिभाष्यते। ऐश्वर्यं इच्छा एव ऐश्वर्यं स्पष्टम्। और शक्ति ही किम? जगत प्रतिभावों में यह सा शक्ति रुच्यते। स्वयं ये सस्वयं यदि जगत रूपेण प्रकृति रूपेण यत् स्वात्मानं परिणमति तस्य सामर्थ्यं सृजन्त्या यत् श्रवा भावो जगद रूपेण प्रकृति भावेन सृजन्त्याः यत् भवतः अनायासः श्रमाभावः तद्भवति बलम्। वो श्रमा भावः एव बलम्। तत्र श्रमस्य अर्थात् भगवतः नारायणस्य यया शक्त्या जगत भावं प्रकृति भावं आपन्नस्य और सृष्टि इत्यादौ प्रवृत्तस्य
यत् अनायासता भवति क्रीडत्वेन अखिलं जगत् देवस्यैष स्वभावोऽयम् आप्तकामस्य का स्पृहा स्वभावमात्रं तत् कश्चित् आयासः भगवतः न भवति सृजन्त्या शक्त्याः सृजन्त्याः यत् श्रमस्य अभावः अर्थात् सहजतया क्रीडत्वेन अखिलं जगत् यदि इति वा यस्य संवित्तिः क्रीडत्वेन अखिलं जगत् यः विश्वस्य विश्वं तस्य क्रीडा इत्यादिकं भवति यथा बालकः अनायासेन क्रीडां करोति तद्वत् सृष्ट्यादौ यस्य श्रमस्य अभावः भवति अर्थात् श्रमः न भवति तस्य नाम बलम् भरणं यच्च कार्यस्य बलं शक्त्यनुशकेन तत्प्राहुर्भरणं तत्त्व कोविदा तस्य भरणं नाम पालनं भरणं पालनम् एव अन्यत् किमपि वा निर्वाह होता कार्य का निर्वाह अच्छा भरणं यच्च कार्यस्य कार्यरूप प्रपञ्चस्य यत् पालनं भवति स भगवान् सृष्ट्वेतं जगत् तस्य च स्थितिं चिकीर्षु भरणं मन्यत्र स्थित्यर्थं कार्यस्य बलं तच्च प्रचक्षते शक्त्यंशकेन तत्प्राहुर्भरणं तत्त्वकोविदः तो तस्य कार्यस्य भरणं यद् भवति शक्त्यंशकेन तस्य तत्त्वकोविदाः तत् भरणम् अर्थात् तस्य बलम् इति नाम बलं कार्यस्य बलं श्रमाभावः बलं तत्र कार्यस्य भरणं यद् भवति भरणं नाम अस्य हिंद्यां लिखितं निर्वाह दीर्घ काल तक जो कार्य का निर्वाह करता उसे भी बल कहते हैं बलं बलस्य अपरः पर्यायः भरणं यत् प्रोक्तम् विकारविरहो वीर्यं प्रकृतित्वेऽपि मे सदा स्वभावं हि जहात्याशु क्षीरसागरात् पयोदधि समुद्भवे दुग्धात् यथा दधिः यथा पयः दुग्धं दधिरूपेण परिणतः सन् स्वभावं जहाति परित्यजति दुग्धं शीतलं मधुरं भवति तर्हि अम्लं भवति स्वाद अम्लस्वाद अम्लं भवति तद्वत् यः विकाररहितो वीर्यं प्रकृतित्वेऽपि मे सदा प्रकृतित्वेऽपि मम यत् प्रकृतित्वेऽपि प्रकृतेः परिणामित्वेऽपि यन् मयि विकाराभावः विकारविरहत्वं यत् मम स्वभावः तस्य नाम वीर्यम् स्पष्टं नास्ति जगद्भावेऽपि सा नास्ति जगद्भावेऽपि सा नास्ति विकृतिर्मम नित्यता विकृति नित्य नहीं होती ईश्वरम् अहं तेषु न ते मयि अस्य शिवदृष्टि इत्यस्मिन् अतीव भगवतः प्रभावेणैव विश्वादिरूपं बिभ्रन्नपि परमेश्वरः स्वमहिमातः प्रच्युतः न भवति एवं जगदाद्याकारेण विकारमापन्नः अपि परमेश्वरे यत् स्वतः विकाराभावः विकारविरहत्वं तस्य भवति तत्स्वरूपमेव वीर्यं भवति तस्य नाम वीर्यं विक्रमः कथितो वीर्यम् ऐश्वर्यांशः तु सतु स्मृतः वीर्यं नाम विक्रम एव विक्रमः पराक्रमः शौर्यं तो विक्रमः कथितो वीर्यं तो वीर्यं भवति ऐश्वर्यस्य अंशः सहकार्यानपेक्षा मे सर्वकार्यविधौ हि सा तस्य सहकारी कश्चित् अन्यः कश्चित् सहकारी वीर्यस्य नापेक्षते स्वयमेव सर्वकार्यविधौ हि या सर्वकार्यविधौ यत् सहकारी भवति तस्य अत्र अपेक्षा नास्ति तेजश्रेष्ठं गुणं प्राहु तमिमं तत्त्ववेदिनः पराविभव सामर्थ्यं तेजः केचित् प्रचक्षते षष्ठः गुणः तत्त्ववेदिनः तेज इति कथयन्ति तेजः पराभिभव सामर्थ्यं केषाञ्चित् मते तेजः नाम परेषाम् अभिभवस्य सामर्थ्यं
तेजो हि तेजः नाम परेषां स्व वीर्य पराक्रम इत्यादिभिः अन्येषां परेषाम् अविभवः अर्थात् पराविभव सामर्थ्यं पराः भवन्ति विसदृशाः नो चेत् तत्र तु उत्तमनायकोचितं नास्ति यं कमपि उत्तमः नायकः न जिगृक्षति न न न न दर्शयति तद्वदेव तत्र तेजो वर्तते तत्तु तर्हि तु तद्वदेव तेजो सर्वे वर्तते सर्वेपि गुण्डाजनाः तेजस्विनः भविष्यन्ति यतोहि अन्येषां अविभव सामर्थ्यं भवत्येव सर्वेषां पराविभव सामर्थ्यं विसदृशानाम् असुरप्रवृत्तीनाम् अभिभवे यत् सामर्थ्यं तत्तेज ऐश्वर्ये योजयन्त्येके तेजस्तत्तेजः तत्तेजस्तत्त्वकोविदाः इति पंचगुणा एते ज्ञानस्य श्रुतयोमलाः तेजस्य तत्त्वं केचन कोविदाः तत्त्वज्ञाः महात्मानः तेजस्तत्त्वम् ऐश्वर्यांशं यदा पुरा बलम् इति ऐश्वर्यांशं बलम् आसीत् अन्यत् किमपि वा ऐश्वर्यांशं बलं वीर्यं वीर्यं वीर्यम् ऐश्वर्यांशः ऐश्वर्यांशं तद्वत् तेजश्च ऐश्वर्यांशम् इति केचन इच्छन्ति इति पंचगुणा एते ज्ञानस्य श्रुतयो मलाः तो यदि ऐश्वर्येऽन्तरभावः तेजः इत्यस्य पंचैव गुणाः अवशिष्यन्ते यदि तेजः पृथक् गण्यते तर्हि षड्गुण्यं ज्ञानाद्या षड्गुणा मे एते षड्गुण्यं मम तद्वपुः उद्यतीत्थं सशिक्षाया ममायुततमी कला मम अयुततमी कला अयुत दशसहस्रतमा कला सशिक्षायाः कृते उद्यति इत्थम् उद्यति इत्थम् अनया रीत्या सशिक्षुनिवेशे भूता उद्यते सशिक्षायाः कृते मम अयुततमी दशसहस्रांश तमा कला एवं अनया रीत्या उद्येति अर्थात उद्गच्छति ज्ञानाद्या षड्गुणा इति षड्गुण्यं मम तद्वपुः मम वपुः शरीरं षड्गुणमयम् और गुणाः सन्ति ज्ञान शक्ति बल वीर्य तेजः ऐश्वर्य शुद्धात्मको वर्गस्तथा क्रोडीकृतोऽखिलः तत्र शुद्धमयं मार्गं व्याख्यास्यामि सुरेश्वरी अभिव्यक्ता अनभिव्यक्ता षड्गुण्यक्रममुज्ज्वलम् आलम्बित चतुरूपं रूपं पारमेश्वरम् तो एवं अशुद्धात्मकः वर्गः तया अयुततमया कलया सहस्रांश परिमितया कलया सर्वं शुद्धात्मकम् अशुद्धात्मकं यत्किमपि वर्तते तत्सर्वं तया क्रोडीकृतं स्वस्मिन् स्थापितम् तो शुद्धात्मकं मार्गम् अशुद्धात्मकं मार्गम् अग्रे वक्ष्यते। ओम पद्मे स्थितां पद्मवर्णां तामिहोपकुय ये किं वर्तते उत्तर लक्ष्मी सूक्तं किमस्ति अस्य उत्तरं पद्मान्ने पद्मिनि पद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्ताम् पद्मानिनि पद्मिनि पद्मपत्रे पद्मप्रिये पद्मदलायताक्षे विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। अग्रे किमस्ति सरसजनिलये सरोजहस्ते धौलतरांशु गन्धमाल्य शोभे भगवती वल्लभे त्रिभुवनभूतिकरे प्रसीदमयि विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां विष्णोः प्रियसखीं देवीं नमाम्यच्युतवल्लभाम्। अग्रे सरसजनिलये सरोजहस्ते धौलतरांशु गन्धमाल्य शोभे भगवती वल्लभे त्रिभुवनभूतिकरे प्रसीदमयि
विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां विष्णुप्रियसखीं देवीं नमाम्यच्युतवल्लभाम्। पद्मानने पद्मरूपो पद्म धनमग्ने धनं वायु धनं सूर्यो धनं वसो धनम इंद्रो बृहस्पतिर्वरुणं धनमश्विनौ वैनदय्य सोमं पयो वित्रः सोम धनस्य सोमिनो मह्यं ददात् सोमिनः न क्रोधो न मात्सर्यं न लोभो न शुभामति भवन्ति खलु पुण्यानां भक्तानां श्रीसूक्तं जपे सरसिजनिलये सरोजहस्ते धवलधरां शुभगन्धमाल्यशोभे भोधिवरवल्लभे मनोगे त्रिभूतिकप्रसीदमह्यं विष्णुपत्नी क्षमां देवी माधवी माधवप्रियं विष्णुप्रियसखीं देवीं नमाम्यच्युतवल्लभाम्। अस्मात् शुद्धमार्गम् अशुद्धात्मकं वर्गः श्वः अध्येष्यामः। नारायण। नमो नारायण। प्रणमामि